चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम मम अभीष्ट फल सिद्ध्यर्थम इष्ट काम्यार्थ फल सिद्ध्यर्थम आयुः वर्चः यशः बलादि बुद्ध्यर्थम श्री आदित्य अंबिका सतनाम पूजाक्यं कर्म करिष्ये अक्षुतोदकं ఎలా చేద్దాం స్టూల్ తోట నేనైతే రాలే వచ్చింది చూడు Amen.
मातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्मता आपो जनयताचनः ॐ हिरण्यवर्णाश्रयः पावकाः यासुजातः कश्यपोजास्मिन्नः अग्निव्यागृहं दुरेविरोधास्तमः आपश्यग्रस्योना भवन्तु श्री आदित्य अम्बिका गणनादा महाविष्णुसहित सोमेश्वराय नमः इति शुद्धोदक स्नानं समर्पयामि तथा पञ्चामृतस्नानो प्रथमतः आप्यायस्वेति क्षीरम् ॐ आप्यायस्व समेतते विश्वतस्त्वमवृष्णीयं भवावाक्यस्य सङ्गते सद्यो जातं प्रपद्यां सद्यो जातावरे नमः भवे भगवनाथवरे भवस्तमान् भवो भवाय नमः श्री आदित्य अम्बिका गणनाथ महाविष्णुसहित सोमेश्वराय नमः श्री क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं शुद्धोदकं समर्पयामि क्षीरस्नानं समर्पयामि क्षीरस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि दधिक्रामणेति दधि ॐ विष्णुस्य वाचः नमो बलवितरणाय नमो बलाय नमो उत्तमपन्थनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः श्री आदित्याम्बिका गणनाथ महाविष्णुसहित सोमेश्वराय नमः इति दधिस्नानं समर्पयामि दधिस्नानानन्तरं शुद्धोदकं समर्पयामि ॐ शुक्रमसिद्ध्योतिरिसुदेवोदेवोस्मिनोत्पुरा अच्छिद्रेण पवित्रेण अवोस्य रश्मिभिः घोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः श्री अम्बिका गणनाथ महाविष्णुसहित सोमेश्वराय नमः इति आद्यस्नानं समर्पयामि अनन्तरं शुद्धोदकं समर्पयामि मधुः అందులో పెరిగేసిపోయారు నేను చెప్పినా కూడా సపరేట్ ॐ सर्वातारतायते मदक्षरन्ति सिद्धवः माद्येर्नस्वन्तोषधीः मधुनक्तमुदोषसि मधुमाप्पाति मधुं प्रजः मधुभ्योरस्तु नः पितः मधुमाम्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्यैर्गावो भवन्तु नः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इति मधुना स्नापयामि अनन्तरं शुद्धोदकं समर्पयामि ॐ स्वादुपमस्वेति तत्परः ॐ स्वादुपमस्विद्याय नमः स्वादुन्द्राय सोमीदुनाम्ने स्वादमुखाय वर्णाय स्वादुरेन्द्रस्पतिवे मधुमाङ्गलाभ्यः ईशानसर्वविद्यानाम् ईश्वरसर्वभूतानां ब्रह्माण्डब्रह्मणोदब्रह्म शिवोऽस्तु सदाशिवोऽं सोमेश्वराय नमः शर्करस्नानं समर्पयामि अनन्तरं शुद्धोदकं समर्पयामि धनारिकेलं याः फलनीर्या फला पुष्पायाष्टपुष्पिणीः बृहस्पते प्रसूता स्थानं मुञ्चन्ति असहा ॐ नमो भगवतो कृष्णात् शिवं यस्य दशान्तं प्रयच्छमे सोमेश्वराय नमः नारिकेल जलस्नानं समर्पयामि अनन्तरं शुद्धोदको भविष्यामयोगवस्थानं महेरणायुच्यते योगशिवतमोरसस्तस्य भागे देखणः उषतेरिव मातरः तस्मा अनन्नवामवो यस्य क्षयाय जिन्वता आपो जनयताचनः अतः शुद्धोदकस्नानं समर्पयामि पदङ्गत्वेन
ईश्वरे सर्वभूतानां तार्लोपत्वयेन्द्रियं सरस्यो गन्धो गन्धर्वेश्वरद्विषः परिमोदो मानसो गन्धस्समा गन्धस्वरविद्विषतां श्री सोमेश्वराय नमः इति गन्धोदकं समर्पयामि अनन्तरं शुद्धोदको समर्पयामि पशुमान् भवति चन्द्रमानः पशुमान् भवति एवं सोमेश्वराय नमः शुद्धोदकं समर्पयामि घोदकं समर्पयामि अनन्तरं दूर्गोदकम् ओम मानो महांता भगवानो भगवानो भगवाना अक्षितो मानो देशवरमो मानं मया भारतनगरोत्तरी सहा श्री सोमेश्वराय नमः बुद्धो परोपस्थानं भवत्काले मंगलो भोगो समर्पयामि मंगलो द्राक्षा गणो गन्धं पुष्टिवर्धनो श्री उमेश्वराय नमः रुद्राक्षरकर्पयामि अनन्तरं शुद्धोदकं समर्पयामि तथा भस्मोदकम् मानो महाभगवान् भगवान् शुद्धभगवान् चिदो मानो ओम श्री आदित्याम्बिका गणनाथमहाविष्णुसहित सोमेश्वराय नमः इति भस्मोदक समर्पयामि भस्मोदकस्थानन्तरं शुद्धोदकं समर्पयामि अनन्तरं भूतानां माता मेदिनी महदा महेशा ऋत्विजा जगद्गुर्वे पृथ्वी बहुला विश्वाभूतानां श्री सोमेश्वराय नमः इति दरिद्रोदक स्नानं समर्पयामि अनन्तरं शुद्धोदको समर्पयामि ओम
आदित्यात्मिका गणनाथ महाशक्तिदा सोमेश्वराय नमः इति कुङ्कुमोदका स्नानं समर्पयामि शुद्धोदको समर्पयामि अनन्तरं शुद्धोदकं समर्पयामि यथा ओम सुब्रो जानू सुब्रो जाना हरे भवे नादे हरे भवसमा भवो भवाय नमः श्री आदित्यात्मिका गणनाथ महाशक्तिदा सोमेश्वराय नमः श्री स्नानं समर्पयामि अनन्तरं शुद्धोदकं अग्निहोत्रात्मने विश्वाभ्यां नमः वर्षपूर्णमासात्मने विष्णुभ्यां नमः श्रावणमास्यात्मने महिलाभ्यां नमः षोडशबन्धात्मने नामकाभ्यां नमः योगेश्वरात्मने कृष्णाभ्यां नमः सर्वज्ञे प्रदलगच्छा श्रावणमास्यात्मने शिवाले विष्णु ज्योतिष्ठोमात्मने त्रयादि औषधो सर्वकृतात्मने अस्तायपदो भूर्भुवस्वरोमिति दिग्बन्धः ध्यानो ॐ आगद्धालो संवृद्धो मागद्ध प्रतिपत्ये जगतः पितरौ वन्दे पार्वती परमेश्वरौ ॐ शम्भवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रभगव शम्भवे नमः ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रिगुणाय त्रिगुणाय त्रिगुणाग्नि आराधनाय
पुरुषं जातमत्यः तेन देवाय दत्ता साध्यादेश
वायुव्यान आरभ्यान् ग्राम्याश्रये तस्मात् विज्ञातसर्वतः यजस्रावान् विघ्निरे चन्द्रानं च विघ्निरे तस्मात् तस्मादजायत तस्मादश्वा अजायन्त एके च वयादितः गावो हरिघ्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः तदिदाव्यकल्पयन् मगन्तिमस्य कौ बाहु काबूरोपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः गुरुतदस्यैवैश्यः मध्याग्निश्रोत्रो अजायत चन्द्रमामनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्योत्समवर्तत मध्यां भूमिर्दिशश्रोत्रात् तथा लोकात् अकल्पयन् वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि शिवा भूतनिदास्ते धाता प्रस्ताद्यमुदाचकार शक्रप्रविद्वान् प्रतिचतुरतः त्वमेवं विद्वान् अमृतैः भवति नान्यं भक्ता अयनाय विद्यते यज्ञेन यज्ञमयदेवाः देहनागं महिमानस्तुजन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्य सम्भूतस्तुतिर्येषाः च विश्वकर्मणः समवर्तदादि तस्य त्वष्टार्जनरूपमेति तत्पुरुषस्य विश्वमाजामन्त्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्परस्तात् तमेवं वृत्तं सिद्धमतः भवति नान्यस्पन्ददेवेनाय प्रजापतिश्चरति गर्भे अन्तः आजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदतः यो देवेभ्यः आगमति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे विषं ब्राह्मणं जनयन्तः देवा अग्निरदं ब्रुवन् यस्त्वैवं प्राहात् तस्य देवा अश्वशे इष्टते अश्मीश्चरभ्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मणीषाण अमुं मणीषाण सर्वं मणीषाण ॐ तच्छम्योराप्रणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तिनः स्वस्तिर्मानुषेभ्यः पूर्वञ्जिकाविशेषं चिन्नो अस्तु द्विपदे चक्षुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वसिंहं विश्वं नारायणं देवमक्षरं परमं पदं विश्वरं परमाणं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषं विश्वं वजेवते पदे विश्वस्याश्वरं शाश्वतं शिवमच्युतं नारायणं महावीर्यं विश्वात्मनं परायणं नारायण परो नारायणपरः नारायणपरं ब्रह्मानन्दं नारायणपरः नारायणपरो ध्याताध्यानं नारायणपरः विच्छिन्नजगति सर्वदुष्यते सूर्येव अन्तर्प्रतिष्ठितं सर्वं नारायणस्य अनन्तरं ययं जगतो समुद्रेशं विश्वशक्मौ सर्वं प्रतिष्ठितं तस्य मध्ये
ನಾರ್ಮಲ್ ಕೊಡಿ. పట్టుకోదండి. ओम शांति शांति शांति। भुवनेश्वराय नमः। सहस्रधाराभिषेको समर्पयामि।
दर्शनं विलक्षस्य दर्शनं पापनाशनम् अघोर पाप संहारं शिवार्पणं नमते विष्णुरूपाय లైవ్ వస్తుంది ఫేస్బుక్లో లైవ్ వస్తుంది. चंद्रशेखर चंद्रशेखर